श्रीमद् वाल्मीकि रामायणं सुंदरकांडं चतुष्षष्टितमः सर्गः। सुग्रीवेणैव मुक्तस्तु सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत्। सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितशूरैः दिवमेवोत्पपातः। सयतैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद् भूमौ तद्वनं प्रविवेशः। सप्रविष्टो मधुवनं ददर्श हरियूतपान् विमदानुद्धतान् सर्वान् मेहमानान् मधूतकं सतानुपागमद्वीरो भद्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णमिदं हृष्टवदद्गतम्। सौम्यरोषो न कर्तव्यो यदेभिः परिवारणम् आज्ञानां द्रक्षिभिः क्रोधाद् भवन्तः प्रतिषेधिताः। श्रान्तो दूरादनुप्राप्तो भक्षयस्व स्वकं मधु युवराजस्त्वमीशश्च वनस्यास्य महाबलम्। मैक्यात् पूर्वं कृतो रोषस्तद्भवान् क्षन्तुमर्हति। यतैव हि पिता ते भूत्पूर्वं हरिण हरिगणेश्वरः तथा त्वमपि सुग्रीवो नान्यस्तु हरिसत्तम। आख्यातं हि मया गत्वा पितृव्यस्य तवानघ इहोपयानं सर्वेषामेतेषां वनचारिणां भवदागमनं श्रुत्वा सहैर् वनचारिभिः प्रहृष्टा न तुरुष्टोऽसौ वनं श्रुत्वा प्रदर्शितं। प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वास् तानीति होवाच प्रार्थिवः। श्रुत्वा दधिमुखस्तैतद् वचनं श्लक्ष्मणमङ्गदः अब्रवीत् तान् घरिश्रेष्ठ वाक्यं वाक्यविशारदः। शङ्के श्रुतोऽयं वृत्तान्तो रामेण हर्युतपाः अयं च हर्षादाख्याति तेन जानामि हेतुना तक्षमं नेह न स्थातुं कृते कार्ये परन्तपाः। पीत्वा मधु यथा कामं विक्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र वानरः। सर्वे यथा मां वक्ष्यन्ति समेत्य हरिपुङ्गवाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहं। नाज्ञापयितुम् मोषोऽहं मीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं बलात्। ब्रूवता चाङ्गदस्यैवं श्रुत्वा वचनमुत्तमं प्रहृष्टमनसो वाक्यम् इदम् उच्चूर्वनौकसः। एवं वक्ष्यति को राजन् प्रभुः सन्वानरर्षभ ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित् सन्नतिर्हि तवा ख्याति भविष्यच्छुभयोग्यतां। सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः। स यत्र हरिवीराणां सुग्रीवप्रतिरव्ययः त्वया ह्यनुक्तैर् हरिभिर् नैव शक्यं पदात्पदं क्वचिद् गन्तुं हरिश्रेष्ठ ब्रूमः सत्यमिदं तु ते। एवं तु वदतां तेषामङ्गतः प्रत्यभाषत साधु गच्छाम इत्युक्त्वा समुत्पेतुर्महाबलाः। उत्पतन्तम् अनुत्पेतुः सर्वे ते हरियूतपाः कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवोपलाः। अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं तेम्बरं सहसोत्पत्य वेगवन्तः प्लवङ्गमाः।
विनदन्तो महानादं घनावादि वातेरितो इता मता इता यता अंगदे समनुप्राप्ते सुग्रीवो वानरेश्वरः उवाच शोकसंतप्तं रामं कमललोचनं समाश्वसिः भद्रं ते दृष्ट्वा दृष्टा देवी न संशयः नागन्तुमिह शक्यं तैर् अतीत समयौरिः यौरिः समयैरिह अङ्गदस्य प्रहर्षाच्च जानामि शुभदर्शन न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतामङ्गदो वरः यद्यत् कृत्यानामीदृश स्यादुपक्रमः भवेतुं दीनवदनो भ्रान्त भ्रान्तविप्लतमानसः पितृपैतामहं चैतत् पूर्वकैरभि रक्षितं न मे मधुवनं हन्या दृष्ट्वा जनकात्मजां कौसल्या सुप्रजा राम समाश्वसिः सुव्रत दृष्टा देवी न सन्देहो न चान्येन हनुमता न ह्यस्य कर्मणो हेतुः साधने तद्वदो भवेत् हनुमतीह सिद्धिश्च मतिश्च मति मतिसत्तम व्यवसायश्च शौर्ये च श्रुतं चापि प्रतिष्ठितं जाम्बवान् यत्र नेता स्यात् अङ्गदश्च हरीश्वरः हनुमान् शाप्यधिष्ठाता न तत्र गतिरन्यता मा बभूश्चिन्ताय चिन्ता सय समायुक्तः सम्प्रत्यमित विक्रम यदा हि दर्पिता दर्पितोद्दग्रा सङ्गता काननौकसः नैषा मकृतकार्यान् आमीदृश स्यादुपक्रमः वनभङ्गेन जानामि मधूनां भक्षणेन च ततः किल किला शब्दं शुश्रावसन् नभ अम्बरे शुश्रावसन्नमम्बरे हनुमत् कर्म दृप्तानां नदतां काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव तत श्रुत्वा निनादं तं कपीनां कपिसत्तमः आयतां चितलाङ्गूलः सोऽभवद् दृष्टमानसः अजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं तेऽङ्गद प्रमुखा वीरा प्रहृष्टाश्च मदान्विताः नेपेतुर्हरिराजस्य समीपे राघवस्य च हनुमान् च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवाय निवेदयत् दृष्टात् वेदीति हनुमद् वदनाद मृदो मृतोपमम् आकर्ण्य वचनं रामो हर्षमापस लक्ष्मणः निश्चितार्थं ततस्तस्मिन् सुग्रीवं पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतो बहुमानाद वैक्षतं प्रीत्या च परमोपेतो राघवः परवीरः बहुमानेन महता हनुमन्तम् अवैक्षत इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुष्षष्टितमः सर्गः।